नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मालार्जी। भारतराष्ट्रस्य वित्तमेखलां समूलं परिवर्तनं कर्तुं पर्याप्तं क्रूड ऑयल सञ्चयम् आण्डमान निकोबार द्वीपसमूह समीपे अनावृतः अस्ति। 1 लक्षं कोटी टन समान क्रूड ऑयल तैलस्य सान्निध्यं तत्र अस्ति इति पठनम्। इयं निधिः भारतस्य वित्तमेखलां सजीवां कर्तुं पर्याप्तां भवति। राष्ट्रसम्पद्व्यवस्था च 300 ट्रिलियन डॉलर मूल्यात् 20 ट्रिलियन डॉलर मूल्येषु आगच्छति इति केन्द्र पेट्रोलियम मन्त्री श्री हरदीप सिंह पुरी प्रस्तौति स्म। मलेशिया राष्ट्रे प्रवर्तितस्य लुलु संघस्य 6 हाइपर मार्केट शृङ्खलानां प्रवर्तनानि स्थगितानि सन्ति। 16-द्विसहस्रतमे वर्षे प्रवर्तनम् आरभ्य 21-द्विसहस्रतमवर्षं यावत् लुलु वाणिज्यकेन्द्रेषु व्यापारं वर्धयितुं न शक्यते इत्यतः एव स्थगनस्य कारणमिति ज्ञायते। अप्रधानपत्तनेषु एव व्यापारशालायाः स्थापनम् इत्यतः एव व्यापारे ऊनत्वं सञ्जातमिति ज्ञायते। समानरीत्या इन्दोनेशिया राष्ट्रे अपि लुलु हाइपर मार्केट प्रवर्तनं स्थगितम् अस्ति। धन्यवादः।